नामधेयस्य एतेषां सह कुटुम्बानां सह बान्धवानां क्षेमस्थैर्यधैर्यवीर्य विजयावयायुरारोग्यरासित्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विधबलपुरुषार्थसित्यर्थम् आध्यात्मिक आदिदैविकादिभौतिकतापत्रेणार्थं मनोभीष्टकामनासित्यर्थं राजद्वारे राजमुखे सर्वरादिग्विजयप्रसादादित्यर्थं मनोभीष्टकामनासित्यर्थं मनोभीष्टकामनासित्यर्थं राजद्वारे राजमुखे सर्वरादिग्विजयप्रसादादित्यर्थं यजमानस्य व्यापारसंस्थानां नामकायाः दिनदिनाभिवृद्ध्यर्थं महालक्ष्मी परिपूर्णता कृपाकटाक्षरासित्यर्थं अप्राप्य लक्ष्मी प्राप्त्यर्थं प्राप्य लक्ष्मी स्थिरनिवासदासित्यर्थं मध्यदिवसे यजमानस्य नूतन सिनिमा इंडस्ट्री नामधेयस्याद्य सप्तदेवता पूजाख्यं कर्म करिष्ये कलश आराधनाख्यं कर्म करिष्ये तदंगा कलश आराधनाख्यं कर्म करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्चयेत् ओम कलयस्य मुखे विष्णु अण्डे रुद्रासमाचिताः मूले तत्तथितो ब्रह्मा मध्ये मातुगणस्पताः उच्चोदोषाकरादर्वे सप्तद्दीपावसुन्दरः ऋग्वेदोदय जर्वेदः सामवेदो धर्मणः अङ्गैष्टादयिता सर्वे कलशाम्बुसमाचिताः ओम आकलशे सदा पवित्रे परीशिच्यते मुक्ते रत्नेषु वर्तते ओम आपो वा इदकं सर्वं विश्वाभूतान्यावः प्राणावापो नमाव सम्राडापो विराडापः स्वराडापो योगुष्याव सत्यमापः सर्वा देवता आपो भोर्भुवस्वरापो ओम गंगे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु पूजा द्रव्याणि देवता आत्मानं च सम्प्रोक्षयेत् पवित्र पवित्रो वा सर्वाविस्ताङ्गो स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तरश्रुतिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः वरुणा सचेते तरंगा श्रीमन्महागणाधिपतिध्यान पूजाख्यं कर्म करिष्ये ओम गणानान्त्वा गणपतिं ववामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्वन्मन्नोतिभिस्सीरदादनम् ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानोचानवशिष्यम् अवपश्चात्ता आदो पुरस्तात्ता आदो अवोत्तरात्ता आद अवदक्षिणात्ता आद अवचोर्ध्वात्ता आद अवाधरात्ता आद सर्वनो मां पाहि वाहि समन्ता त्वं वाङ्मयस्त्वं जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरं मनुस्वारप्रधरः अर्धे नृतं दारेणुद्धं येदत्तमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपं मनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः जैजा गणेश विद्या गणगुरुः जगद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणिं समर्पयामि आसनार्थं पुष्पाणिं समर्पयामि ओम इमं मे वर्णश्रुतीव मध्या च वृणया त्वामवस्रादिके दत्त्वायामि वन्दमान सदा चास्तो यमानो अविर्भे अहेणमानो वर्णेन बोध्यं प्रमाण आयु प्रमोजि वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षाय नमः ओम इमं मे वर्णश्रुतीव मध्या च वृणया त्वामवस्रादिके दत्त्वायामि वन्दमान सदा चास्ते यमानो अविर्भे अहेणमानो वर्णेन बोध्यं प्रमाण आयु प्रमोजि वर्णान्तर्यामिने नमः भगवन्
समर्पयामि वर्णान्तर्यामि भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि आवाहिता देवताभ्यो नमो नमः हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थम् उपवेदार्थं च अक्षतां समर्पयामि वस्त्रार्थम् उपवेदार्थं च अक्षतां समर्पयामि दिव्यश्री चन्दनं समर्पयामि गन्धद्वारां तदादुष्टां नित्यपुष्टां गरीहिणीं ईश्वरीं सर्वभूतानां तामिहोपये हरिद्राचूर्णं समर्पयामि कुङ्कुमारि परिमलद्रव्याणीं समर्पयामि ॐ विष्णोर्नकं वीर्याणि प्रमोजं व्यपातिमानुमेरजागुं श्रियोस्कवायुरुत्तरकं जरस्तं विचक्रमाण त्रेदोर्गाय विष्णोरराटमसि विष्णो पृष्ठवसि विष्णोष्टं त्रेस्तो विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवसि विष्णवे त्वां नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् लक्ष्मीनारायणाभ्यां नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि अग्निन्नप्पायुकृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविराजं जुहोतना यस्य वाञ्जरश्वयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः सकृत्तिकाभिरविसंवसानः अग्निर्नो देवस्व विदधातो प्रजापते रोहिणी वेदपत्नी श्रीसुब्रह्मण्यस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि नीलां देवीकुं शरणमहं प्रपद्ये सुतरसे तरसे नमः गृणाहि कृतपते सविरारिपत्तये प्रेस्पदे वृन्दिराजानोऽस्तु ध्रुवादिशा विष्णुपत्ये घोराष्ट्रे जाना अनुदा प्रणो देवी सरस्वती वाजे विर्वाजिनी वदे धीनामवित्र्यवत् श्रीमहासरस्वत्यै नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि ॐ नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्थलम्बोदराय करन्दाय विद्याविनाशिने शिवदुताय श्रीवरदमूर्तये नमो नमः श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सर्वं नमामि परमात्मिकां वाचं पद्मालयां पद्मां ज्योतिं स्वाहां सुधां सुधां धन्यां हिरण्महीं लक्ष्मीं नित्यपुष्टां विभावरीं अतिदीप्तां वसुधां वसुधारिणीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं दासीभूसमस्तदेवनितां लोकैकदीपाङ्कुरां श्रीवन्द्वन्दकटाक्षलब्धः ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरिता वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीरवरलक्ष्मी प्रसन्ना महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मीम् आवाहयामि स्थापयामि पूजयामि महालक्ष्मी नमः ध्यायामि ध्यानं समर्पयामि वेङ्कटेशं ननादो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ श्रीवेङ्कटेश्वरस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्री आञ्जनेयस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आञ्जनेयस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि
ॐ हिरण्यवर्णां हरणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां यङ्गामश्वं पुरुषाणहम् अश्वपूर्वामृतमद्यामस्ति नागप्रबोधिनीं श्रियं देवीमुपक्मये श्रीर्मादेवी च कांसोऽस्मितां हिरण्यप्राकारमार्तां ज्वलन्तीं दुग्धां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिनोपक्मये श्रियं चन्द्रां प्रभासामि सदा ज्वलन्तीं श्रियं लोके देवदुष्टां मुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणश्चित्तां त्वां नुने आदित्यवरणे तपदोतिजात वनस्पतिस्तवृक्षोदबिल्वः तस्य फलानि तपदानुदन्तो मायान्तराय भाग्यलक्ष्मीः उपैतमां देवसवकीर्तिश्च मणिना सह प्रादुर्बोधोऽस्मि राष्ट्रे सङ्कीर्तिवृद्धिं ददातु मे शक्तिवादामलां ज्येष्ठा लक्ष्मीनादयाम्यहं महादेव्यै च विद्महे विष्णुपत्नी च धीमहि लक्ष्मीः प्रचोदयात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मी अयवदनस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणिं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि आपो इष्टामयो भुवस्तानभूते दादनः महेरणाय जग्विते शिवतमोरधस्यवाचेतनः वृषदेव मातरः तस्मारङ्गमावो यस्य क्षयाय आपो जनयदाचरः स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्धम् उपवीदार्धं च अक्षरां समर्पयामि दिव्यश्रीचन्दनं समर्पयामि ॐ गन्धद्वारान्तरादिश्यां नित्यविष्टाङ्गरीजिनीम् ईश्वरीं सर्वभूतानां दामिहोपक्मये श्रियं मनसत्था ममागूरिं वाचः सत्यमधीमहे पयोनां रोपमन्नस्महि श्रीश्रियदाम्यसः गन्तमेन प्रजाभूतामि सम्भवगर्तमां श्रियं वासे मे कुले मातरं पद्ममालिनीम् आवत्सुरेन्द्रजिक्लानिक्लीलपद्मे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आर्द्रामिष्करणीं पुष्टिं स्वर्णां हेममालिनीं सूर्यामिरण्महीं लक्ष्मीं जातवेदो ममावह आर्द्रामिष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्महीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विद्मेयं कामश्वं पुरुषाणं महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ऋषिकेशाय नमः नावाय नमः ॐ दोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदाय नमः ॐ शुद्धाय नमः ॐ विभूत्यै नमः ॐ सुरभ्ये नमः ॐ वरमात्मकाय नमः वाजे नमः पद्माय नमः पद्मलाय नमः सुजय नमः स्वाहाय नमः सदाय नमः धन्याय नमः जय नमः ॐ लक्ष्मी नमः नित्यपुष्टाय नमः विभावर्यै नमः ॐ आदित्ये नमः दीप्ते नमः दीप्ताय नमः वसुदाय नमः वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कान्तायै नमः ॐ क्षमायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ अनुग्रहवरायै नमः ॐ रुद्रये नमः ॐ मनगायै नमः ॐ हरिवल्लभायै नमः ॐ शोकायै नमः ॐ नमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्षै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुखे नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादामुखे नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चतुर्रूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दुशीतलायै नमः ॐ आक्लाजनन्यै नमः ॐ पुष्ट्यै नमः ॐ शिवायै नमः ॐ शिवकर्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः विश्वजनन्यै नमः ॐ दुष्ट्यै नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करणे नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः
नमः ओम भास्कर्ये नमः ओम बिल्वलयाय वरारोहाय नमः तस्मिन्ये नमः सुन्दराय नमः उदाराङ्गाय नमः ओम हरण्ये नमः ओम हेममालिन्ये नमः ओम धरधान्यकरे नमः ओम श्रीमहालक्ष्मी नमः ओम नानाविधपरिमलपत्रोष्पाणि समर्पयामि सुपरिमलधूपमाग्रापयामि वनस्पतिर्ममे दिव्यै नानागन्धेषु तन्वितः अग्रेव सर्वदेवानां धूपोऽयं प्रतिगच्छतां धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं नन्दर्शयामुद्दीप्यज्ञानवेद भक्त्यन्यर्दिममावचोरक्यमक्यमावहजीवरञ्जलिजोरिदा साक्षात् प्रत्यक्षदीपं नन्दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि फलनेर्याफलापुष्पायास्तपुष्पिणे बृहस्पतिर्प्रचोदास्तान पुञ्जन्वगुं वसः ఇప్పుడు నేను చెప్పేది విన్నావంటే ఎగిరి గంతేస్తావు. ముందు విషయం చెప్పండి, ఎగిరి గంతేయాలో ఎగిరి తన్నాలో నేను చూసుకుంటా. ఇప్పుడు నేను చెప్పేది విన్నావంటే ఎగిరి గంతేస్తావు. సదనే సత్యాయనే సీదా भूमिर्भौम्नाद्योर्वर्णान्तरिक्षं महित्वा उपस्थे रे विरिरेक्तिमन्नादमन्नाद्यायादरे आयङ्गो पृष्ठरक्षमीरसनन्मातरं पुनः पितरं च प्रियं सुहाद्रिकं श्रद्धा विराजितवाक्पतङ्गाय श्रिये तदने सत्यायने महोद्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रवत्ने व्यापिने सरजितयः वायुमते जलशयने श्रियन्दातारो परिवेदिने सोपरिदत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमां यच्युतवल्लभां धनुर्धरायै प्रवोजम्यपार्थिवानुवेरजागुंसयोस्कवायुरुत्तरकं सरस्तं विचक्रमाणस्त्रेदोरुगायो विष्णोरराटपसि विष्णो पृष्ठपसि विष्णोष्टप्त्रेस्तो विष्णोस्युरसि विष्णो त्रिवमसि वैष्णवसि विष्णवे त्वा तदस्य प्रियविवादोऽस्यां नरो यत्र देवयो
स्यादुसदा देवी वासवी ब्रह्मवर्चसप्रतिनोद्री सदने सत्यायिनी सीता समुद्रवती सावित्री मनोदेवी मह्यङ्गी महोदरणे महोद्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी जलशयिनी श्रियन्दातारो परिमेदिनी सो परिदत्तङ्गाया विष्णुपत्नी महीं देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां तनोर्धरायै विद्महे सर्वसिद्धि च धीमहि तन्नो दरा प्रचोदयात् सदने सत्यायिनी सीता समुद्रवती सावित्री मनोदेवी मह्यङ्गी महोदरणे బుజ్జి తల్లి సాంగ్ అయితే చాలా చాలా అంటే చాలా బాగుంది నిజంగా ఇంద్రపత్ని వ్యాపిని సరజదయా వాయువతి జలశయని శ్రియందాతారో పరిమేదిని సోపరిదత్తంగాయ విష్ణుపత్ని మహీం దేవీ మాధవీ మానవప్రియాం లక్ష్మీం తనోదరాయై విద్మహే సర్వసిద్ధి ధీమహి తన్నో దరా ప్రచోదయాత్. బుజ్జి తల్లి సాంగ్ అయితే చాలా చాలా అంటే सदने सत्यायिनी सीता समुद्रवती सावित्री मनोदेवी मह्यङ्गी महोदरणे महोदरिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिनी सरजदया वायुमती जलशयिनी श्रियन्दातारो परिमेदिनी सोपरिदत्तङ्गाया विष्णुवती महीं देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनोर्धरायै विद्महे सर्वसिद्धि च धीमहि तन्नोदरा प्रचोदयात्. निर्नम्पारिवृत्तिकाः नक्षत्रं देवमिन्द्रियं मासां विचक्षणम् अविराजं जुहोदना यस्य पान्तिरश्वयो यस्य केतवः यस्येमा विश्वाम्भुवनः अग्निर्नो देवस्य विदे ददातु यथा देवेव शरदस्य वीरा रोहिणी देवदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमाना प्रजापतिकं हविषा वर्तयन्तः प्रिया देवानामुपयातु यज्ञं सोमो राजा मृगशीर्षेण आगन्य शिवन्नक्षत्रं प्रियमस्य राम आप्यायमानो बहुधा जने चोरेत प्रजां विदमाने ददातु यत्ते नक्षत्रं मृगशीर्षमस्ति प्रियगं राजं प्रियतमं प्रियाणां तस्मै देव सविता विदेव शन्नयेति द्विपदे शञ्जनिष्पदे. द्विपदे आर्द्रया रुद्रप्रथमानयेति श्रेष्ठो देवानां पतिजग्नियानां विश्वस्य वर्त्री जगदप्रतिष्ठापादे तां द्वेषो अभयन्नोऽस्तो विवीरस्य पदयस्याम इदगुं सर्पेभ्यो अविरष्टुदिष्टम् आश्लेषा येषा अनुयन्तु चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्वासु येन अग्निरक्ताः एवं लोकं प्रियतं क्षियन्ते यागुश्च विद्मया भगो देवी फल्गुणी राविवेशा भगस्येत्रं प्रसवं विवेद आयातु देवस्विदोपयात् चलन्ति वेव शरदस्सवीराया फलनीर्या फला पुष्पायास्त पुष्पिणी बृहस्पतिर्प्रसोदास्तानो मुञ्चन्वगुंग्रसः ओमिर्भूं नाद्योर्वरुणान्तरिक्षं महित्वा वस्ते निरेविरेग्निमन्नादमन्नाद्यायाददे आयङ्गो पृष्ठुर्मातरं पुनः प्रोक्ष्या परिशिच्या ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम जानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये वाणीयं समर्पयामि उत्तराभोजनं समर्पयामि
हस्तो प्रक्षालयामि पादो प्रक्षालयामि ताम्बूलार्थे अक्षतां समर्पयामि सुवर्णमन्त्रपुष्पदक्षिणां समर्पयामि मङ्गल नीराजनदीपं सन्दर्शयामि ओम लक्ष्मी चरणलाक्षांगसाक्षात् श्रीवत्सवक्षरे क्षेमङ्गराय दर्वेजां श्रीरङ्गेजाय मङ्गलं श्रियकान्ताय कल्याणदये हृदये दिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् अस्तु श्रीस्तरकस्तूरीवासनावासितोरदे श्रीहस्तगिरिनाथाय देवराजाय मङ्गलं कमलाकुजकस्तूरीकर्तमाङ्कितवक्षरे यादवाद्रिवासाय सम्पत्पुत्राय मङ्गलं नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा प्राणनादाय श्रीजगन्नाथाय मङ्गलं सोचिष्टमालिका बन्धगन्धबन्धुरिष्टवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलं मङ्गलाशासनपरे आनन्दमङ्गलनीराजनदीपं सन्दर्शयामि जलादिक्यां नमस्कारां समर्पयामि ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रस्ताग्निस्तराष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण अभिषा तस्मै देवाभिब्रवन् अयं च ब्रह्मणस्पतिः ध्रुवन्ते ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रस्ताग्निस्तराष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण अभिषा तस्मै देवा अभिब्रवन् अयं च ब्रह्मणस्पतिः ओम वृद्ध्यास्महव्ये नमसोमसद्य मित्रं देवं मित्रदेयन्नोऽस्तु अनुराधान् अभिषा वर्धयन्तः शतं देवेम शरदः सवीरा आयुष्येवेन्द्रिये प्रतिष्ठते।